प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी 40 कोटि कത്തോलिका विश्वासिनाम् अजपालस्थाने चरित्रे इदं प्रथमतया अमेरिका राष्ट्रात् नूतन मार्पार्पा आरोहितवान् 67-द्विशततम मार्पापा भवति अमेरिका राष्ट्रवंशीयः कर्दिनाल रॉबर्ट फ्रांसिस प्रेवो लियो चतुर्दशीयः इति नाम्ना एव सः विख्यातः भवेत्। स्वस्य स्थानप्रख्यापनात् परं वतिकान् सेंट पीटर्स बसिलिका बाल्कनीम् आगत्य सः भक्तजनान् अभिमुखीकृत्य रात्रौ 9:40 वादनसमये संवादे परस्परदर्शने सेतुं निर्माय सदा समाधाने वर्तितव्यमिति प्रथमं सन्देशम् अदात्। जर्मनी राष्ट्रम् अन्तर्देशीय छात्रान् उपरिपठनार्थम् आह्वयति। अतीतचतुर्वर्षेषु 27,000 छात्राणाम् अध्ययन अनुवादं जर्मनी राष्ट्रेण कृतमस्ति। अत्र अतीतवर्षे 43 मितानां छात्राणां संख्यावर्धनम् अंकितम्। विसा कर्मप्रवेशानुमतिसंख्या क्रमातीतं वर्धयति च। विदग्धकर्मकराणाम् आप्रवासनं प्रोत्साहयितुं नूतनकर्मपद्धतिमपि जर्मनी राष्ट्रम् आविष्करोति। धन्यवादः।